ஓம் ஸ்ரீமாத்ரே நமஹ. ஸ்ரீ குருப்யோ நமஹ. ஸ்ரீ லலிதா ஸ்தவரத்னம் ஆர்யா த்விஷதி. வந்தே கஜேந்திரவதனம் வாமாங்காரூடவல்லபாஷ்லிஷ்டம் குங்குமபராகஷோணம் குவலயினி ஜாரகோரகாபீடம் சஜயதி சுவர்ணசைலः सकलजगच्चक्रसङ्घटितमूर्तिः काञ्चननिकुञ्जवाटी कन्दलदमरी प्रपञ्चसङ्गीतः हरिहयनैरृतमारुत हरितामन्तेष्वस्थितं तस्य विनुमः सानुत्रितयं विधिहरिगौरीशविष्टपादारम् मध्ये पुनर्मनोहर रत्नरुचिस्तबकरञ्जितदिगन्तम् उपरि चतुश्शतयोजन मुत्तुङ्गं शृङ्गपुङ्गवमुपासे तत्र चतुश्शतयोजन परिणाहं देवशिल्पिना रचितं नानासालमनोज्ञं नमाम्यहं नगरमादिविद्यायाः प्रथमं सहस्रपूर्वक षट्शतसङ्ख्याकयोजनं परितः वलयीकृतस्वगात्रं वरणं शरणं व्रजाम्ययो रूपं तस्योत्तरे समीरण योजनदूरे तरङ्गितच्छायः घटयतु मुदं द्वितीयो घण्टास्तनसारनिर्मितः सालः उभयोरन्तरसीमन् युद्धामभ्रमररञ्जितोदारम् उपवनमुपास्महे वय मूरीकृतमन्दमारुतस्यन्दम् आलिङ्ग्य भद्रकालीमासीनस्तत्र हरिशिलाश्यामां मनसि महाकालो मे विहरतु मधुपानविभ्रमे नेत्रः तार्तीयीको वरणस्तस्योत्तरसीं निवातयोजनतः ताम्रेण रचितमूर्तिस्तनुतामाचन्द्रतारकं भद्रं मध्ये तयोश्च मणिमय पल्लवशाखा प्रसूनपक्ष्मलितां कल्पानोकहवाटीं कलये मकरन्दपङ्किलावालां तत्र मधुमाधवश्री तरुणीभ्यां तरलदृक्चकोराभ्याम् आलिङ्गितोऽवतान्मा मणिशं प्रथमर्तुरातपुष्पास्त्रः नमत तदुत्तरभागे नाकिपतोल्लङ्घिशृङ्गसङ्गातं सीसाकृतिं तुरीयं सितकिरणालोकनिर्मलं सालं सालद्वयान्तराले सरलालिकपोतचाटुसुभगायां सन्तानवाटिकायां सक्तं चेतोऽस्तु सततमस्माकं तत्र तपनातिरूक्षः साम्राज्ञी चरणसान्द्रितस्वान्तः शुक्रशुचिश्रीसहितो ग्रीष्मर्तुर्दिशतु कीर्तिमाकल्पम् उत्तरसीमनि तस्योन्नतशिखरोत्कम्पिहाटकपताकः प्रकटयतु पञ्चमो नः प्राकारः कुशलमारकूटमयः प्राकारयोश्च मध्ये पल्लवितान्यभृतपञ्चमोन्मेषा हरिचन्दनध्रुवाटी हरतादामूलमस्मदनुतापं तत्र नभश्रीमुख्यैस्तरुणीवर्गैः समन्वितः परितः वज्राटहासमुकरो वाञ्छापूर्तिं तनोतु वर्षर्तुः मारुतयोजनदूरे महनीयस्तस्य चोत्तरे भागे भद्रं कृषीष्टषष्ठः प्राकारः पञ्चलोकधातुमयः। अनयोर्मध्ये सन्तत मङ्कूरदिव्यकुसुमगन्धायां मन्दारवाटिकायां मानसमङ्गीकरोतु मे विहृतिम्। तस्यामिषोर्जलक्ष्मी तरुणीभ्यां शरदृतुः सदा सहितः अभ्यर्चयन् सजीयादम्बा मामोदमेदुरैः कुसुमैः। तस्य श्रीसङ्ख्ययोजन दूरे देदीप्यमानशृङ्गौघः कलदौतकलितमूर्तिः कल्याणं दिशतु सप्तमः सालः। मध्ये तयोर्मरुत्पत लङ्घितविटपाग्रविरुतकलकण्ठा श्रीपारिजातवाटी श्रियमणिशं दिशतु शीतलो देशा। तस्यामतिप्रियाभ्यां सह केलन् सह सहस्य लक्ष्मीभ्यां सामन्तो जशकेतोर्हेमन्तो भवतु हेमवृद्ध्यै नः। उत्तरतस्तस्य महान् उद्भटहुतभुक्षिकारुणमयूखः तपनीयकण्डरचितस्तनुतादायुष्यमष्टमो वर्णः। कादम्बविपिनवाटी मणयोर्मध्ये भुवि कल्पिता वासां कलयामि सूनकोरक कन्दलितामोदतुन्दिलसमीरां। तस्यामतिशिशिराकृति रासीनस्तपतपस्य लक्ष्मीभ्यां शिवमणिशं कुरुतान्मे शिशिरर्तुः सतत शीतलदिगन्तः। तस्यां कदम्बवाट्यां तत्प्रसवामोदमिलितमधुगन्धं सप्तावरणमनोज्ञं शरणं समुपैमि मन्त्रिणी शरणं। तत्रालये विशाले तपनीया रचिततरलसोपाने माणिक्यमण्डपान्तर्महिते सिंहासने सुमणिखचिते बिन्दुत्रिपञ्चकोण विपन्नृपवसुवेददलकुरे काड्ये चक्रे सदा निविष्टां षष्ट्यष्टत्रिंशदक्षरेशाणि। तापिञ्च मे च काबां ताळिदळघटितकर्णताटङ्गां ताम्बूलपूरितमुखीं ताम्रादरबिम्बदृष्टदरहासां कुङ्कुमपङ्किलदेहां कुवलयजीवातुषावकवतंसां कोकणदशोणचरणां कोकिलनिक्वाणकोमलालापां वामाङ्गगलितचूलीं वनमाल्यकदम्बमालिकाभरणां ताललन्तिकाञ्चित मुग्धालिकमिलितचित्रकोदारां करविधृतकीरशावक कलनिनदव्यत्तनिखिलनिगमार्तां वामकुचसङ्गिवीणावादन सौख्यादमीलिताक्षियुगाम् आपाटलां शुकधरामादिरसोन्मेष वासितकटाक्षाम् आम्नाय सारगुलिकामाद्यां सङ्गीतमातृकां वन्दे। तस्य च सुवर्णसालस्योत्तरतस्तरुण कुङ्कुमच्छायः शमयतु मम सन्तापं सालो नवमः स पुष्परागमयः। अनयोरन्तरवसुधाः प्रणुमः प्रत्यग्रपुष्परागमयीः सिंहासनेश्वरी मनोचिन्तन निस्तन्द्रसिद्धनीरन्ध्राः। तत्सालोत्तरदेशे तरुणजपाकिरणधोरणी शोणः प्रशमयतु पद्मराग प्राकारो मम पराभवं दशमः। अन्तरभूकृतवासान् अनयोरपनीतचित्तवैमत्यान् चक्रेशीपदभक्तांश्चारणवर्गाणहर्निशं कलये। सारङ्गवाहयोजनदूरे सङ्घटितकेतनस्तस्य गोमेदकेन रचितो गोपायतु मां समुन्नतः सालः। वप्रद्वयान्तरोर्व्यां वटुकैर्विविधैश्च योगिनी बृन्दैः सततं समर्चिताया सङ्कर्षण्याः प्रणौमि चरणाब्जम्। तापसयोजनदूरे तस्य समुत्तुङ्गगोपुरोपेतः वाञ्छापूर्त्यै भवतात् वज्रमणिनिकरनिर्मितो वप्रः। वर्णद्वितयान्तरतो वासजुषो विहितमधुरसास्वदाः रम्भादिविबुधवेश्या रचयन्तु महान्तमस्मदानन्दम्। तत्र सदा प्रवहन्ति तटिनी वज्राभिदाचिरं जीयात् चटुलोर्मिजालनृत्यत् कलहंसी कुलकलक्वणितपुष्टा। रोदसी तस्या रुचिरे वज्रेषि जयति वज्रभूषाढ्या वज्रप्रदानतोषित वज्रिमुखत्रिदशविनुतचारित्रा। तस्योदीच्यां हरितिस्तव कितशुषमावलीडवियदन्तः वैडूर्यरत्नरचितो वैमल्यं दिशतु चेतसो वर्णः। अधिमध्यमेतयोः पुनः अम्बाचरणावलम्बितस्वान्तान् कार्कोटकादिनागान् कलयामः किं च बलिमुखान् दनुजान्। गन्धवः सङ्ख्ययोजन दूरे गगनोर्ध्वजाङ्गिकस्तस्य वासवमणिप्रणीतो वरणो बहलयतु वैदुषीं विशदाम्। मध्यक्षूण्यामणयोर्महेन्द्रनीलात्मकानि च सरांसि शातोदरी सहायान् भूपालानपि पुनः पुनः प्रणुमः। आशुगयोजनदूरे तस्योर्ध्वं कान्तिधवलितदिगन्तः मुक्ता विरचितगात्रो मुहुरस्माकं मुदे भवतु सालः। आवृत्योरधिमध्यं पूर्वस्यां दिशि पुरन्दर श्रीमान् अभ्रमुविटादिरूढो विभ्रममस्माकमणिशमातनुतात्। तत्कोणे व्यजनश्रुतोमरपात्रश्रुवान्न शक्तिधरः स्वाहा स्वदा समेतः सुखयतु मां हव्यवाहनः सुचिरम्। दक्षिणदिगन्तराले दण्डधरो नीलनीरदच्छायः त्रिपुरापदाब्जभक्तस्तिरयतु मम निखिलमहंसां निकरम्। तस्यैव पश्चिमायां दिशि दलितेन्दीवरप्रभाष्यामः केटासि यष्टिधारी केदानपणयतु यातु दानो मे। तस्या उत्तरदेशे धवलाङ्गो विपुलजशवरारूढः पाशायुधातपाणिः पाशी विदलयतु पाशजालानि। वन्दे तदुत्तरहरित्कोणे वायुं चमूरुवरवाहम् कोरकिततत्त्वबोधान् गोरक्षप्रमुखयोगिनोऽपि मुहुः। तरुणीरिडा प्रदानास्तिस्रो वा तस्य तस्य कृतवासाः प्रत्यग्रकापिशायन पाणपरिभ्रान्तलोचनाः कलये। तल्लोकपूर्वभागे धनदं ध्यायामि शेवधिकुलेशम् अपि भद्रमुख्यान् अम्बाचरणावलम्बिनो यक्षान्। तस्यैव पूर्वसीमनि तपनीया रचितगोपुरे नगरे कात्यायनी सहायं कलये शीतांशुकण्डचूडालम्। तत्पुरषोडशवरणस्थलभाजस्तरुणचन्द्रचूडालान् रुद्राध्याये पठितान् रुद्राणि सहचरान् भजे रुद्रान्। पवमानसङ्ख्ययोजन दूरे बालतृन्मे चकस्तस्य सालो मरकतरचितः सम्पदमचलां श्रियं च पुष्णातु। आवृत्तियुग्मान्तरतो हरितमणिनिवहमे च केदेशे हाटकताली विपिनं हालाघटघटितविटपमाकलये तत्रैव मन्त्रिणी गृहपरिणाहं तरलकेतनं सदनं मरकतसौधमनोज्ञं दद्यादायुंषि दण्डनातायाः। सदने तत्र हरिन्मणि सङ्घटिते मण्डपे शतस्तम्भे कार्तस्वरमये पीठे कनकमयाम्बुरुहकर्णिका मध्ये बिन्दुत्रिकोणवर्तुल षडष्टवृत्तद्वयान्विते चक्रे सञ्चारिणि दशोत्तर शतार्णमनुराजकमलकलहंसी कोलवदना कुशेशय नयना कोकारि मण्डितशिखण्डा सन्तप्त काञ्चनाभा सन्ध्यारुणचेल संवृतनितम्बा हलमुसलशङ्खचक्राङ्कुशपाशाभयवरस्फुरितहस्ता कूलङ्कषानुकम्पा कुङ्कुमजम्बालितस्तनाभोगा धूर्तानामतिदूरा वार्ताशेषावलग्नकमनीया आर्ताली शुभदात्री वार्ताली भवतु वाञ्छितार्थाय। तस्याः परितो देवी स्वप्नेषुन्मत्तभैरवी मुख्याः प्रणमत जम्बिन्याद्या भैरववर्गांश हेतुकः प्रमुखान्। पूर्वोक्तसङ्ख्ययोजन दूरे भूयांशु पाटलस्तस्य विद्रावयतु मदार्तिं विद्रुमसालो विशङ्कटद्वारः। आवरणयोरहर्निशम् अन्तर्भूमौ प्रकाशशालिन्या आसीनमम्बुजासनम् अभिनवसिन्दूरगौरमहमीडे वरणस्य तस्य मारुत योजनतो विपुलगोपुरद्वारः सालो नानारत्नैः सङ्घटिताङ्गः कृषीष्टमदभीष्टम् अन्तरकक्ष्यामणयो रविरलशोभापि चण्डिलोद्देशां माणिक्यमण्डपाख्यां महतीमधिहृदयमनिशमाकलये। तत्र स्थितं प्रसन्नं तरुणतमालप्रवालकिरणाभं कर्णावलम्बिकुण्डल कन्दलिताभीषुकवचितकपोलम् शोणादरं शुचिस्मित मेनाकवदनमेदमानकृपं मुग्धैनमदविशेषक मुद्रितनिटिलेन्दुरेकिकारुचिरं नालीकदलसहोदर नयनाचलघटितमनसि जाकूतं कमलाकठिनपयोदर कस्तूरीगुसृणपङ्किलोरस्कं चाम्पेयगन्धिकैश्यं शम्पासब्रह्मचारिकौशेयं श्रीवत्सकौस्तुभधरं श्रितजनरक्षाधुरीणचरणाब्जं कम्बुसुदर्शनविलसत् करपद्मं कण्ठलोलवणमालं मुचुकुन्दमोक्षफलदं मुकुन्दमानन्दकन्दमवलम्बे। तद्वरणोत्तरभागे तारापतिबिम्बचुम्बिनिजशृङ्गः विविधमणिगणघटितो वितरतु सालो विनिर्मलां दिशनाम्। प्राकारद्वितयान्तर कक्ष्यां पृथुरत्ननिकरसङ्कीर्णां नमत सहस्रस्तम्भक मण्डपनाम्नातिविश्रुतां भुवने। प्रणुमस्तत्र भवानी सहचरमीशानमिन्दुकण्डधरं शृङ्गारनायिकामनुशीलनभाजोऽपि भृङ्गिनन्दिमुखान् तस्यै नवाकयोजन दूरे वन्दे मनोमयं वप्रम्। अङ्कुरन्मणिकिरणामन्तरकक्ष्यां च निर्मलामणयोः तत्रैवामृतवापीं तरलतरङ्गावलीडतटयुग्मां मुक्तामयकलहंसी मुद्रितकनकारविन्दसन्दोहां शक्रोपलमयभृङ्गी सङ्गीतोन्मेषघोषितदिगन्तां काञ्चनमयाङ्गविलसत्कारण्डवषण्डताण्डवमनोज्ञां कुरुविन्दात्मकहल्लक कोरकशुषमा समूहपाटलितां कलये सुधास्वरूपां कन्दलितामन्दकैरवामोदां तद्वापि कान्तराले तरले मणिपोतसीं निविहरन्तीं सिन्दूरपाटलाङ्गीं सितकिरणाङ्कुरकल्पितवतंसां पर्वेन्दुबिम्बवदनां पल्लवशोणादरस्फुरितहासां कुटिलकबरीं कुरङ्गी शिशुनयनां कुण्डलस्फुरितगण्डां निकटस्थपोतनिलयाः शक्तिशयविधृतहेम शृङ्गजलैः परिषिञ्चन्तीं परितस्तारां तारुण्यगर्वितां वन्दे प्रागुत्तसङ्ख्ययोजनदूरे प्रणमामि बुद्धिमयसालम्। अनयोरन्तरकक्ष्याम् अष्टापदपुष्टमेदिनीं रुचिरां कादम्बरी निदानां कलयाम्यानन्दवापिकां तस्यां शोणाश्मणिवह निर्मित सोपानश्रेणिशोभमानतटीं माणिक्यतरणिनिलयां मध्ये तस्यामदारुणकपोलाम् अमृतेशीत्यभिधानामन्तः कलयामि वारुणीं देवीं। सौवर्णकेनिपातन हस्ता सौन्दर्यगर्विता देव्यः तत्पुरतस्थितिभाजो वितरन्त्वस्माकमायुषो वृद्धिं तस्य पृषदश्वयोजन दूरे हङ्कारसालमतितुङ्गं वन्दे तयोष मध्ये कक्ष्यां बलमानमलय पवमानाम्। विनुमो विमर्शवापि शौशुम्न सुधास्वरूपिणीं तत्र वेलातिलङ्घ्यवीची कोलाहलभरितकूलवनवाटीं तत्रैव सलिलमध्ये तापिञ्च दलप्रपञ्चसुषमाभां श्यामलकञ्चुकलसितां श्यामाविटबिम्बडम्बरहरास्याम् आबुग्नमसृणचिल्ली हसितयुग्मशरकार्मुकविलासां मन्दस्मिताञ्चितमुखीं मणिमयताटङ्कमण्डितकपोलां कुरुविन्दतरणिनिलयां कुलाचलस्पर्धिकुचनमन्मद्यां कुङ्कुमविलिप्तगात्रीं कुरुकुल्लां मनसि कुर्महे सततं तत्सालोत्तरभागे भानुमयं वप्रमाश्रये दीप्तं मद्यञ्च विपुलमणयोर्मन्ये विश्रान्तमातपोद्गारम्। तत्र कुरुविन्दपीठे तामरसे कनककर्णिका घटिते आसीनमरुणवाससमम्लानप्रसवमालिकाभरणं चक्षुष्मती प्रकाशन शक्तिच्छाया समारचितकेलिं माणिक्यमुकुटरम्यं मन्ये मार्ताण्डभैरवं हृदये इन्दुमयसालमीडे तस्योत्तरतस्तुषारगिरिगौरम् अत्यन्तशिशिरमारुत मणयोर्मध्यञ्च चन्द्रिकोद्गारम्। तत्र प्रकाशमानं तारानिकरैः परिष्कृतो देशम् अमृतमयकान्तिकन्दलमन्तः। कलयामि कुन्दसितमिन्दुं शृङ्गारसालमीडे शृङ्गोल्लसितं तदुत्तरे भागे मध्यस्थले तयोरपि महितां शृङ्गारपूर्विकां परिकां तत्र मणिनौ स्थिताभिस्तपनीया विरचिता ग्रहस्ताभिः शृङ्गारदेवताभिः सहितं परिकाधिपं भजे मदनं शृङ्गारवर्णवर्यस्योत्तरतः सकलविबुधसंसेव्यं चिन्तामणिगणरचितं चिन्तां दूरीकरोतु मे सदनं मणिसदनसालयोरधि मद्यं दशतालभूमिरुहदीर्घैः पर्णैः सुवर्णवर्णैर्युक्तां काण्डैश्च योजनोत्तुङ्गैः मृदुलैस्तालीपञ्चकमानैर्मिलितां च केसरकदम्बैः सन्ततगलितमरन्दस्रोतो निर्यन्मिलिन्दसन्दोहां पाटीरपवनबालक दाटी निर्यत्परागपिञ्जरितां कलहंसी कुलकलकल कूलङ्कषनिनदनिचयकमनीयां पद्मावटीं भजामः परिमलकल्लोलपक्ष्मलोपान्तां वलयितमूर्तिर्भगवान् वह्निक्रोशान्नतश्चिरं पायात् तत्राधारे देव्या पात्रीरूपः प्रभाकरः श्रीमान् द्वादशकलासमेतो द्वान्तं मम बहुलमान्तरं विन्द्यात् तस्मिन् दिनेशपात्रे तरङ्गितामोदममृतमयमर्घ्यं चन्द्रकलात्मकममृतं सान्द्रीकुर्यादमन्दमानन्दम् अमृते तस्मिन्नभितो विहरन्त्यो विविधमणितरणिभाजः षोडशकलासुधांशो शोकादुत्तारयन्तु मामनिशम् तत्रैव विहृतिभाजो दातृमुखाणां च कारणेशानां सृष्ट्यादिरूपिकास्ताः शमयन्त्वखिलाः कलाश्च सन्तापं कीनाशवरुणकिन्नर राजदिगन्तेषु रत्नगेहस्य कलयामि तान्यजस्रं कलयन्त्वायुष्यमर्घ्यपात्राणि पात्रस्थलस्य पुरतः पद्मारमणविधि पार्वतीशानां भवनानि शर्मणेनो भवन्तु भासा प्रदीपितजगन्ति सदनस्यानलकोणे सततं प्रणमामि कुण्डमाग्नेयं तत्र स्थितं च वह्निं तरलशिखा जटिलमम्बिका जनकं तस्यासुरदिशि तादृश रत्नपरिस्फुरितपर्वणवकाढ्यं चक्रात्मकं शताङ्गं शतयोजनमुन्नतं भजे दिव्यं तत्रैव दिशि निषण्णं तपनीयध्वजपरम्पराश्लिष्टं रथमपरं च भवान्या रचयामो मनसि रत्नमयचूडं भवनस्य वायुभागे परिष्कृतो विविध वैजयन्तीभिः रचयतु मुदं रतेन्द्रः सचिवेशान्या समस्तवन्द्यायाः कुर्मोदिहृदयमनिशं क्रोडास्याया शताङ्गमूर्धन्यं रुद्रदिशि रत्नदाम्नो रुचिरशलाका प्रपञ्चकञ्चुकितं परितो देवी दाम्नः प्रणीतवासा मनुस्वरूपिण्यः कुर्वन्तु रश्मिमाला कृतयः कुशलानि देवतानि किलाः प्राग्द्वारस्य भवानी दाम्नः पार्श्वद्वया रचितवासे मातङ्गी किटिमुख्यौ मणिसदने मनसि भावयामि चिरं योजनयुगलभोगा तत्क्रोशपरिणाहयैव भित्त्या च चिन्तामणिगृहभूमिर्जीयादाम्नायमय चतुर्द्वारा द्वारे द्वारे दाम्नः। पिण्डीभूता नवीनबिम्बाभाः विदधतु विपुलां कीर्तिं दिव्यालौहित्यसिद्ध्यो देव्यः। मणिसदनस्यान्तरतो महनीये रत्नवेदिका मध्ये बिन्दुमयचक्रमीडे पीठानामुपरि विरचिता वासं चक्राणां सकलानां प्रथममदस्सीमफलकवास्तव्याः अणिमादिसिद्धयो मामवन्तु देवि प्रभास्वरूपिण्यः। अणिमादिसिद्धिफलकस्योपरि हरिणाङ्कखण्डकृतचूडाः भद्रं पक्ष्मलयन्तु ब्राह्मी प्रमुखाश्च मातरोऽस्माकं तस्योपरि मणिफलके तारुण्योत्तुङ्गपीनकुचभाराः संक्षोभिणी प्रदानाः भ्रान्तिविद्रावयन्तु दशमुद्राः। फलकत्रयस्वरूपे पृथुले त्रैलोक्यमोहने चक्रे दिव्यन्तु प्रकटाख्यास्तासां कर्त्री च भगवती त्रिपुरा। तदुपरि विपुले दिष्ण्ये तरलदृशस्तरुणकोकनदभासः कामाकर्षिण्याद्याः कलये देवी कलाधरशिखण्डाः। सर्वाशा परिपूरकचक्रेऽस्मिन् गुप्तयोगिनी सेव्याः त्रिपुरेशि मम दुरितं तुद्यात् कण्ठावलम्बि मणिहारा। तस्योपरि मणिपीठे ताम्राम्बोरुहदलप्रभाशोणाः ध्यायाम्यनङ्गकुसुमा प्रमुखा देवीश विधृतकूर्पासाः। संक्षोभकारकेऽस्मिंश्चक्रे स्त्री त्रिपुरसुन्दरी साक्षात् गोप्त्री गुप्ततराख्याः गोपायतु मां कृपादया दृष्ट्या। संक्षोभिणी प्रदानाः शक्तिस्तस्योर्ध्ववलयकृतवासाः आलोलनीलवेणीरन्तः कलयामि यौवनोन्मत्ताः। सौभाग्यदायकेऽस्मिंश्चक्रेषि त्रिपुरवासिनी जीयात् शक्तिश्च सम्प्रदायाभिधाः समस्ताः प्रमोदयन्त्वनिशं। मणिपीठोपरि तासां महति चतुर्हस्तविस्तृते वलये सन्ततविरचितवासाः शक्तिः कलयामि सर्वसिद्धिमुखाः। सर्वार्थसाधकाख्ये चक्रे मुष्मिन् समस्तफलदात्री त्रिपुरा श्रीर्मम कुशलं दिशतादुत्तीर्णयोगिनी सेव्या। तासां निलयस्योपरि दिष्ण्ये कौसुम्बकञ्चुकमनोज्ञाः सर्वाज्ञाद्याः देव्यः सकला सम्पादयन्तु मम कीर्तिं। चक्रे समस्तरक्षा करणां यस्मिन् समस्तजनसेव्यां मनसि निगर्भा सहितां मन्ये श्रीत्रिपुरमालिनीं देवीं। सर्वज्ञा सदनस्योपरि चक्रे विपुले समाकलितगेहाः वन्दे वशिनी मुख्याः शक्तिसिन्दूररेणुरुचः। श्रीसर्वरोगहराख्यचक्रेऽस्मिं त्रिपुरपूर्विकां सिद्धां वन्दे रहस्य नाम्ना वेद्याभिः सदा सेव्याम्। वशिनी गृहोपरिष्टाद् विंशतिहस्तोन्नते महापीठे शमयन्तु शत्रुबृन्दं शस्त्राण्यस्त्राणि चादिदम्पत्योः। शस्त्रसदनोपरिष्टाद् वलये बलवैरिरत्नसङ्घटिते कामेश्वरी प्रदानाः कलये देवी समस्तजनवन्द्याः। चक्रेऽत्र सर्वसिद्धिप्रदनामणि सर्वफलदात्री त्रिपुराम्बावतु सततं परापररहस्य योगिनी सेव्या। कामेश्वरी गृहोपरि वलये विविधमनुसम्प्रदायज्ञाः चत्वारो युगनाथा जयन्तु मित्रेश पूर्वकाः गुरवः। नाथ भवनोपरिष्टान्नानारत्नचयमेदुरे पीठे कामेश्याद्य नित्याः कलयन्तु मुदं तिथिस्वरूपिण्यः। नित्या सदनस्योपरि निर्मलमणिनिवह विरचिते दिष्ण्ये कुशलं षडङ्गदेव्यः कलयन्त्वस्माकमुत्तरलनेत्राः। सदनस्योपरि तासां सर्वानन्दमयनामके बिन्दौ पञ्चब्रह्माकारां मञ्चं प्रणमामि मणिगणाकीर्णं परितो मणिमञ्चस्य प्रलम्बमाना नियन्त्रिता पाशैः मायामयी जवनिका मम दुरितं हरतु मे च कच्चाय। मञ्चस्योपरि लम्बन् मदनी पुन्नागमालिका भरितं हरिगोपमयवितानं हरतादालस्य मनिषमस्माकं पर्यङ्कस्य भजामः। पादां बिम्बाम्बुदेन्दुहेमरुचः अजहरिरुद्रेशमयाननलासुर मारुतेश कोणस्तान् फलकं सदा शिवमयं प्रणौमि सिन्दूररेणुकिरणाभम् आरभ्याङ्गेशीनां सदनात् कलितं च रत्नसोपानम् पट्टोपदानगण्डक चतुष्टय स्फुरितपाटलास्तरणं पर्यङ्कोपरिघटितं पातु चिरं हंसतूलशयनं नः। तस्योपरि निवसन्तं तारुण्यश्रीनिषेवितं सततम् आवृन्तपुल्लहल्लकमरीचिकापुञ्जमञ्जुलच्छायम् सिन्दूरशोणवसनं शीतांशुस्तबकचुम्बितकिरीटं कुङ्कुमतिलकमनोहर कुटिलालिकहसितकुमुदबन्धुशिशुं पूर्णेन्दुबिम्बवदनं पुल्लसरोजातलोचनत्रितयं तरलापाङ्गतरङ्गित शपराकनशास्त्रसम्प्रदायार्थम् मणिमयकुण्डलपुष्यन् मरीचिकल्लोल मांसलकपोलं विद्रुमसहोदरादर विसृमरसुस्मितकिशोरसञ्चारम् आमोदिकुसुमशेखरमाणीलभ्रूलतायुगमनोज्ञं वीटीसौरभवीची द्विगुणितवक्त्रारविन्दसौरभ्यं पाशाङ्कुशेक्षु चापप्रसवशस्फुरितकोमलकराब्जं काश्मीरपङ्किलाङ्गं कामेशं मनसि कुर्महे सततम्। तस्याङ्कभुवि निषण्णां तरुणकदम्बप्रसूनकिरणाभां शीतां शुकण्डचूडां सीमन्तन्यस्तसान्द्रसिन्दूरां कुङ्कुमललामभास्वन्निटिलां कुटिलतरचिल्लिकायुगलां नाळीकतुल्यनयनां नासाञ्चलनटितमौक्तिकाभरणाम् अङ्कुरितमन्दहासम् अरुणाधरकान्तिविजितबिम्बाभां कस्तूरिमकरीयुत कपोलसङ्क्रान्तकनकताटङ्कां कर्पूरसान्द्रवीटी कबलितवदनारविन्दकमनीयां कम्बुसहोदरकण्ठप्रलम्बमाणा च मौक्तिककलापां कक्लारदाम कोमल भुजयुगलस्फुरितरत्नकेयूरां करपद्ममूलविलसत्काञ्चनमयकटकवलयसन्दोहां पाणिचतुष्टयविलसत्पाशाङ्कुशपुण्ड्रचापपुष्पास्त्रां कूलङ्कषकुचशिखरां कुङ्कुमकर्दमितरत्नकूर्पासाम् अनुदायादवलग्नाम् अम्बुदशोभासनाभिरोमलतां माणिक्यखचितकाञ्चीमरीचिकाक्रान्तमांसलनितम्बां। करभोरुकाण्डयुगलां जङ्गाजितकामजैत्रतूणीरां प्रपदपरिभूतकूर्मां पल्लवसच्चायपदयुगमनोज्ञां कमलभवकञ्जलोचन किरीटरत्नांशुरञ्जितपदाब्जाम् उन्मस्तकानुकम्पामुत्तरलापाङ्गपोषितानङ्गाम् आदिमरसावलम्बामणिदं प्रथमोक्तिवल्लरीकलिकाम् आब्रह्मकीटजननीमन्तः कलयामि सुन्दरीमनिशं कस्तुक्षितौ पटीयान् वस्तु स्तोतुं शिवाङ्कवास्तव्यम् अस्तु चिरन्तन सुकृतैः प्रस्तुतकाम्याय तन्मम पुरस्तात् प्रभुसम्मितोक्तिगम्यं परमशिवोत्सङ्गतुङ्गपर्यङ्कं तेजः किञ्चन दिव्यं पुरतो मे भवतु पुण्ड्रकोदण्डम् मधुरिमभरितशरासं मकरन्दस्यन्दिमार्गणोदारं कैरविनीविटचूडं कैवल्यायास्तु किञ्चन महोणः अक्षुद्रमिक्षुचापं परोक्षमवलग्नसीम्नित्र्यक्षं क्षपयतु मे क्षेमेतरमुक्षरतप्रेमपक्ष्मलं तेजः भृङ्गरुचिसङ्गरकरापाङ्गं शृङ्गारतुङ्गमरुणाङ्गं मङ्गलमभङ्गुरं मे घटयतु गङ्गाधराङ्गसङ्गिमहः प्रपदाजितकूर्ममूर्जित करुणं बर्मरुचिनिर्मतनदेहं श्रितवर्ममर्म शम्भोः किञ्चन मम नर्म शर्म निर्मातु कालकुरलालिकालिम कन्दलविजितालि विधृतमणिवालि मिलतु हृदि पुलिन जगनं बहुलितगलगरलकेलि किमपि महः कुङ्कुमतिलकितपाला कुरुविन्दच्छाय पाटलदुकूला करुणापयोधिवेला काचन चित्ते च कास्तु मे लीला पुष्पन्दयरुचिवेण्यः पुलिना भोगत्रपाकरश्रेण्यः जीयासुरिक्षुपाण्यः काचन कामारिकेलिसाक्षिण्यः तपनीयां शुकबांसि द्राक्षामाधुर्यनास्तिकवचांसि कतिचन शुचं महांसि क्षपयतु कपालितोषितमनांसि असितकचमायताक्षं कुसुमशरं कुलमुद्वह कृपार्द्रम् आदिमरसादिदैवतमन्तः कलये हराङ्कवासिमकः कर्णोपान्ततरङ्गित कटाक्षविस्पन्दिककण्ठदग्नकृपां कामेश्वराङ्कनिलयां कामपि विद्यां पुरातनीं कलये अरविन्दकान्त्यरुन्तुद विलोचनद्वन्द्वसुन्दरमुखेन्दु छन्दः कन्दलमन्दिरमन्तःपुरमैन्दुशेखरं वन्दे बिम्बिनिकुरम्बडम्बर विडम्बकच्चायमम्बरवलग्नं कम्बुगलमम्बुदकुचं बिम्बोकं कमपि चुम्बतु मनो मे कमपि कमनीयरूपं कमलाम्यन्तः कदम्बकुसुमाढ्यं चम्पकरुचिरसुवेशैः सम्पादितकान्त्यलङ्कृतदिगन्तं शम्पारुचिबरगर्हा सम्पादककान्तिकवचितदिगन्तं सिद्धान्तं निगमानां शुद्धान्तं किमपि शूलिनः कलये उद्यादिनकरशोणानुत्पलबन्धुस्तनन्दया पीडान् करकलितपुण्ड्रचापान् कलये कानपि कपर्दिनः प्राणान् रशनालसज्जगणया रसना जीवातु चापबासुरया घ्राणायुष्करशरया घ्रातं चित्तं कयापि वासनया सरसिजसहयुद्वदृशा शम्पालतिकासनाभिविग्रहया। भासा कयापि चेतो नासामणिशोभिवदनया भरितं नवयावकाबसि चयान्वितया गजयानया दया परया धृतयामिनीशकलया धिया कयापि क्षता मया हि वयम्। अलमलमकुसुमबाणैरबिम्बशोणैरपुण्ड्रकोदण्डैः अकुमुदबान्धवचूडैरन्यैरिह जगति दैवतं मन्यैः कुवलयसदृक्षनयनैः कुलगिरिकूटस्थबन्धुकुचभारैः करुणास्पन्दिकटाक्षैः कवचितचित्तोऽस्मि कतिपयैः कुतुकैः। नतजनसुलभाय नमो नाळिकसनाभिलोचनाय नमः। नन्दितगिरिशाय नमो महसेनवनीपपाटलाय नमः। कादम्बकुसुमदाम्ने कायच्चायाकनायितार्यम्णे सीम्ने चिरन्तनगिरां भूम्ने कस्मैचिदाददे प्रणतिं कुटिलकबरीबरेभ्यः कुङ्कुमसब्रह्मचारिकिरणेभ्यः कूलङ्कषस्तनेभ्यः कुर्मः प्रणतिं कुलाद्रिकुतुकेभ्यः। कोकणदशोणचरणात् कोमलकुरलालिविजितशैवालात् उत्पलसगन्धिनयनात् दुररीकुर्मो न देवतमान्याम्। आपाटलादराणामानीलस्निग्धबर्बरकचानाम् आम्नाय जीवनानामाकूतानां हरस्य दासोऽहम्। पुङ्कितविलासहासस्फुरितासु पुराहिताङ्कनिलयासु मग्नं मनो मदीयं कास्वपि कामारिजीवनाडीषु। ललिता पातु शिरो मे ललाटमम्बा च मधुमतीरूपा भ्रूयुग्मं च भवानी पुष्पशरा पातु लोचनद्वन्द्वम्। पायान्नासाम्बाला सुभगा दन्ताश्च सुन्दरी जिह्वाम् अधरोष्टमादिशक्तिश्चक्रेशी पातु मे चिरं चिबुकम्। कामेश्वरी च कर्णौ कामाक्षी पातु गण्डयोर्युगलं शृङ्गारनायिका व्याद्वदनं सिंहासनेश्वरी च गलम्। स्कन्दप्रसूश्च पातु स्कन्दौ बाहू च पाटलाङ्गी मे पाणी च पद्मनिलया पायादनिशं न कावलीर्विजया। कोदण्डिनी च वक्षः कुक्षिं चाव्यात्कुलाचलतनूजा कल्याणी च वलग्नं कटिं च पायात् कलादरशिखण्डा। ऊरुद्वयं च पायादुमा मृडाणी च जानुनी रक्षेत् जङ्गे च षोडशी मे पायात् पादौ च पाशसृणिहस्ता। प्रातः पातु परामां मध्याह्ने पातु मणिगृहाधीशा शर्वाण्यवतु च सायं पायाद्रात्रौ च भैरवी साक्षात्। भार्यां रक्षतु गौरीं पायात् पुत्रांश बिन्दुगृहपीठा श्रीविद्या च यशो मे शीलं चाव्याचिरं महाराज्ञी। पवनमयी पावकमयी क्षोणीमयी गगनमयी कृपीठमयी रविमयी शशिमयी दिङ्मयी समयमयी प्राणमयी शिवे पाहि। कालिकपालिनि शूलिनि भैरवि मातङ्गि पञ्चमि त्रिपुरे वाग्देवि विन्ध्यवासिनि बाले भुवनेशि पालय चिरं माम्। अभिनव सिन्दूराभामम्ब त्वां चिन्तयन्ति ये हृदये उपरि निपतन्ति तेषामुत्पलनयना कटाक्षकल्लोलाः। वर्गाष्टकमिलिताभिर्वशिनी मुख्याभिरावृतां भवतीं चिन्तयतां सितवर्णां वाचो निर्यान्त्ययत्नतो वदनात्। कनकशलाका गौरीं कर्णव्यालोलकुण्डलद्वितयां। प्रहसितमुखीं च भवतीं ध्यायन्तो ये त एव भूधनदाः। शीर्षाम्बोरुहमध्ये शीतलपीयूषवर्षिणीं भवतीम् अनुदिनमनुचिन्तयतामायुष्यं भवति पुष्कलमवन्याम्। मधुरस्मितां मदारुणनयनां मातङ्गकुम्भवक्षोजां चन्द्रवतंसिनीं त्वां सविधे पश्यन्ति सुकृतिनः केचित्। ललितायास्तव रत्नं ललितपदाभिः प्रणीतमार्याभिः प्रतिदिनमवनौ पठतां फलानि वक्तुं प्रगल्भते सैव। सदसदनुग्रह निग्रह गृहीत मुनिविग्रहो भगवान् सर्वासामुपनिषदां दुर्वासा जयति देशिकः प्रथमः। इति श्रीमहर्षि दुर्वासः विरचितं श्रीललितास्तवरत्नं सम्पूर्णं। श्रीगुरुभ्यो नमः।